ओं श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओं। अथ श्री सुब्रह्मण्य मूलमन्त्रस्तवः। ओं अथातः सम्प्रवक्ष्यामि मूलमन्त्रस्तवं शिवं जपतां शृण्वतां नॄणां भुक्तिमुक्तिप्रदायकं सर्वशत्रुक्षयकरं सर्वरोगनिवारणम् अष्टैश्वर्यप्रदं नित्यं सर्वलोकैकपावनं शरारण्योद्भवं स्कन्दं शरणागतपालकं शरणं त्वां प्रपन्नस्य देहि मे विपुलां श्रियं राजराजसखोद्भूतं राजीवायतलोचनं रतीशकोटिसौन्दर्यं देहि मे विपुलां श्रियं वलारिप्रमुखैर्वन्द्या वल्लीन्द्राणि सुतापते वरदाश्रितलोकानां देहि मे विपुलां श्रियं नारदादिमहायोगी सिद्धगन्धर्वसेवितं नववीरैः पूजिताङ्घ्रे देहि मे विपुलां श्रियं भगवन् पार्वतीसूनो स्वामिन् भक्तार्तिभञ्जना भवत्पादाब्जयोर्भक्तिं देहि मे विपुलां श्रियं वसुधान्यं यशः कीर्तिम् अविच्छेदं च सन्ततेः शत्रुनाशनमत्यासु देहि मे विपुलां श्रियम् इदं षडक्षरं स्तोत्रं सुब्रह्मण्यस्य सन्ततं यः पठेत् तस्य सिद्ध्यन्ति सम्पतश्चिन्तिताधिकाः हृदब्जे नित्यं सुब्रह्मण्यं स्मरन् बुधः यो जपेत् प्रातरुत्थाय सर्वान् कामान्नवाप्नुयात् इति कुमारतन्त्रार्गतं श्रीसुब्रह्मण्यमूलमन्त्रस्तवः सम्पूर्णं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओं नमः शिवाय।